संस्कृत EPG पाठशालायां भवतां सर्वेषां हार्दं स्वागतम्। अहं सतीशः KS श्री लाल बहादुर शास्त्री राष्ट्रीयसंस्कृतविद्यापीठे अद्वैतवेदान्तविभागे सहायक आचार्यः अस्मि। वेदान्तसारस्य प्रथमे पाठे अस्माभिः अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रयेभीष्टसिद्धये इति मङ्गलाचरणम् अधीतम्। इदं मङ्गलाचरणं समग्रवेदान्तार्थप्रतिपादकम् इति अस्माभिः ज्ञातम्। द्वितीये पाठे अस्माभिः अनुबन्धचतुष्टयं ज्ञातम्। अधिकारी, विषयः, सम्बन्धः, प्रयोजनम् इति अनुबन्धाः अस्माभिः ज्ञाताः। तत्र प्रथमे अनुबन्धे अधिकारी इत्यत्र साधनचतुष्टयसम्पन्नः प्रमाता अधिकारी इति अस्माभिः ज्ञातम्। तत्र च साधनचतुष्टयसम्पत्तिः का इत्यपि अस्माभिः ज्ञातम्। तत्र नित्यानित्यवस्तुविवेकः, इहामुत्रार्थभोगवैराग्यं, शमादिषट्कं, मुमुक्षुत्वञ्च इति साधनचतुष्टयम् अस्माभिः अधीतम्। प्रकृतपाठे वयम् अध्यारोपविषये पठामः, गुरूपसदनविषये पठामः, एवं सृष्टिप्रक्रियायाः मूलं किञ्चित् अवगच्छामः। ब्रह्मसूत्रभाष्ये अथातो ब्रह्मजिज्ञासा इत्यत्र अथशब्देन साधनचतुष्टयसम्पत्त्यानन्तर्यम् उक्तम्। एवञ्च साधनचतुष्टयसम्पन्नः ब्रह्म ज्ञातुं वेदान्तवाक्यानां श्रवणे प्रवर्तते। तत्र आदौ बन्धनिवृत्त्यर्थं बन्धस्य ज्ञानमपेक्षितं, बन्धनिवृत्त्यर्थं यत्नः अपेक्षितः, बन्धनिवृत्तेः किं मूलं, कः उपायः इत्यपि ज्ञानमपेक्षितम्। तदेव प्रकृते वेदान्तसारेपि सम्यक् प्रपञ्चते गुरूपसदनम् इति विषये। भिद्यते हृदयग्रन्थिः, छिद्यन्ते सर्वसंशयाः, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इत्यादि वाक्यानि आत्मज्ञानं बन्धनिवृत्तिकारणम् इति प्रतिपादयन्ति। तर्हि आत्मज्ञाननिवर्त्यः बन्धः इति अस्माभिः अवगम्यते। किन्तु पश्यामः, ज्ञानं यद् भवति तद् अज्ञानमात्रं निवर्तयति। तर्हि बन्धः यः अस्माभिः अनुभूयते सः अज्ञानकार्यः इति अस्माभिः ज्ञातुं शक्यते। अत एव आत्मज्ञानेन तस्य निवृत्तिः सम्भवति। यदि आत्मज्ञानेन बन्धनिवृत्तिः वेदान्तानाम् अभीष्टा, तर्हि बन्धस्य कारणं यदज्ञानं तदपि आत्मविषयकमेव इति अस्माभिः ज्ञातव्यम्। अत एव समानविषयकत्वात् ज्ञानाज्ञानयोः निवर्त्यनिवर्तकभावः सम्भवति। अतः आत्मज्ञानेन बन्धकारणम् आत्म अज्ञानं निवर्तते इति अस्माभिः स्वीक्रियते। तर्हि तादृश आत्मज्ञानाय वेदान्तवाक्यानां श्रवणं कर्तव्यं, वेदान्तवाक्यविचारः कर्तव्यः इति ब्रह्मसूत्रेषु प्रथमसूत्रस्य तात्पर्यम्। अथातो ब्रह्मजिज्ञासा इति। किन्तु वेदान्तश्रवणाय गुरुमुख अध्ययनम् अपेक्षितं। तदुच्यते छान्दोग्योपनिषदि आचार्यवान् पुरुषो वेद इति। तर्हि यः आत्मज्ञानं प्राप्तुमिच्छति सः अवश्यं गुरोः सविधे गच्छेत्। प्रकृते इदानीं कः गुरुः, तस्य किं स्वरूपं, सः किम् उपदिशति, कीदृशम् आत्मतत्त्वम् उपदिशति, उपदेशप्रकारः कः इति सर्वम् अस्माभिः इदानीं ज्ञायते। वेदान्तसारे तद्विषये इयं पङ्क्तिः दृश्यते। अयमधिकारी जननमरणादिसंसारानलसन्तप्तः प्रदीप्तशिराः जलराशिमिव उपहारपाणिः श्रोत्रियं ब्रह्मनिष्ठं गुरुम् उपसृत्य तम् अनुसरति इति। मुण्डकोपनिषदि एकं वाक्यं दृश्यते। परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् नास्ति कृतः कृतेन तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत्
समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठम् तस्मै सविद्वानुपसन्नाय सम्यक् प्रशान्तचित्ताय शमान्विताय येनाक्षरं पुरुषे वेद सत्यं प्रोवाचतां तत्त्वतो ब्रह्मविद्याम् इति। तस्यैव वाक्यस्य अर्थः अनया वेदान्तसारपङ्क्त्या सम्यक् प्रदर्श्यते। अयमधिकारी इत्यनेन अयमधिकारी इत्युक्तत्वादेव श्रुतिवाक्यस्य परीक्षलोकान् कर्मचितान् इत्याद्यंशः सङ्गच्छते। तत्र हि किं नित्यं किमनित्यम् इति परीक्षा जाता। ऐहिकं फलं कीदृशम् आमुष्मिकं फलं कीदृशं सर्वेषाम् अनित्यत्वं केवलम् आत्मनः नित्यत्वम् आत्मव्यतिरिक्तस्य सर्वस्यापि अनित्यत्वम् इत्यादि ज्ञानं तु सामान्यतया ज्ञातमेव। तादृशज्ञानवान् वैराग्यसम्पन्नः शमान्वितः सम्यक् प्रशान्तचित्तः कथं भवेत् इत्युक्तौ प्रदीप्तशिराः एव भवेत्। यथा कश्चन पुरुषः आतपात् अत्यन्तं पीड्यमानः जलराशिम् अन्विष्य गच्छति, तद्वदेव प्रदीप्तशिराः इव अयमधिकारी जनन मरणादि सर्वसंसारानलसन्तप्तः। तर्हि एतादृश अनलसन्तप्तः तस्य उपायम् आत्मज्ञानं प्राप्तुं गुरोः सविधे गच्छेत्। आचार्यवान् पुरुषो वेद इत्युक्तत्वात्। इदानीं गुरोः सविधे यदि गच्छेत् तर्हि गुरोः प्रथमं ज्ञानमपेक्षितं। कीदृशः गुरुः अस्माभिः उपसर्तव्यः प्राप्तव्यः इति ज्ञानमपेक्षितं। तदर्थं श्रुतिरेव वदति श्रोत्रियं ब्रह्मनिष्ठम् इति। वेदान्तसारपङ्क्तावपि अयमेव अंशः दर्शितः श्रुतेः श्रोत्रियं ब्रह्मनिष्ठम् इति। श्रोत्रियो नाम वेदवेदान्तपारगः, ब्रह्मनिष्ठश्च तादृशवेदवेदान्तप्रतिपादिते आत्मतत्त्वे एव निष्ठः लीनः यः इत्यर्थः। एवमेव श्रोत्रियत्वम् अकामः तत्त्वस्य उपलक्षणम् इत्यपि अस्माभिः स्वीकर्तव्यम्। यश्च अकामः यश्च श्रोत्रियः यश्च ब्रह्मनिष्ठः तादृशः गुरुः प्राप्तव्यः। तत्र च रिक्तपाणिर्न सेवेत राजानं देवतां गुरुम् इति वचनात् रिक्तपाणिः न गच्छेत्। अत एव श्रुत्या उच्यते समित्पाणिः इति। अत्र समिच्छब्दः उपलक्षणपरः, किञ्चिदुपलक्षयति। समित्पाणिः इत्यनेन गुरोः उपायनजातम् अनुकूलमुपायनजातं स्वीकृत्य इत्यर्थः। एवं सविधिप्राप्ताय शिष्याय गुरुः आत्मज्ञानमुपदिशति। एवञ्च उपनिषत्सु बह्व्यः एतादृश्यः कथाः तत्र तत्र दृश्यन्ते। पिप्पलादः कथं प्रश्नोपनिषदि उपदेशं करोति, श्वेतकेतुः तत्र आरुणे सकाशात् कथम् उपदेशं प्राप्नोति। एवं रूपेण तत्र तत्र गुरुशिष्यसंवादरूपाः आख्यायिकाः उपलभ्यन्ते। स च गुरुः वेदान्ततत्त्वम् आत्मतत्त्वं यदुपदिशति तस्य प्रकारः कश्चन वर्तते। सोऽयं प्रकारः अस्मिन् वेदान्तसारग्रन्थे सम्यक् प्रतिपादितः। सोऽयं प्रकारः वर्तते अध्यारोपापवादन्यायः इति। तदुच्यते अध्यारोप अपवादाभ्यां निष्प्रपञ्चं प्रपञ्चते इति। निष्प्रपञ्चं यदात्मतत्त्वं निर्गुणं निराकारं निष्कलं निष्क्रियं शान्तं तस्य साक्षात् इदमित्थतया प्रतिपादनं न सम्भवति। यद्वस्तु सकलं सगुणं तदेव इदमित्थतया दृष्ट्वा दर्शयितुं शक्यते, वाचा अभिव्याहृत्य बोधयितुं शक्यते। किन्तु यत् निष्कलं निष्क्रियं निर्गुणं च वस्तु वर्तते तस्य उपदेशः कथं स्यात्? अत एव उच्यते अध्यारोप अपवादाभ्यां निष्प्रपञ्चं प्रपञ्चते इति। अयं प्रकारः सः। अयमेव अध्यारोपः अध्यासः इत्यपि उच्यते क्वचित्।
अयं च अन्यः प्रकारः एव वस्तुतः उपदेशप्रकारः एव अन्यः इति कृत्वा अन्यरूपेणापि व्यवस्थापनं दृश्यते। वस्तुनि अवस्त्वारोपः अध्यारोपः इति अध्यारोपस्य लक्षणं। वसति तिष्ठति इति वस्तु यत् सर्वदा वर्तते तद् वस्तु, तत्र यत् कल्पितं भवति तदवस्तु इत्युक्तौ स्व अज्ञानकालेपि यद् वर्तते एव तद् वस्तु, तस्य अज्ञानेनैव वस्तुनः अज्ञानेनैव तस्मिन् वस्तुनि यत् कल्प्यते तद् अवस्तु इति वस्तु अवस्तुनोः स्वरूपम्। यथा उदाहरणार्थं वदामः, मन्दान्धकारे रज्जुं दृष्ट्वा यावत् रज्जुतत्त्वं नावगम्येत तावत् कदाचित् अयं सर्पः इति भ्रान्तिः सञ्जायेत, अथवा इयम् उदकधारा इत्यपि भ्रमः कदाचित् जायते, भूच्छिद्रम् इति कदाचित् भ्रमः जायते। एतत् सर्वमपि यावत् रज्जुतत्त्वं न ज्ञायेत तावत्पर्यन्तमेव भ्रमः। रज्जुतत्त्वे ज्ञाते च भ्रमस्यापि निवृत्तिः। एतावता किं ज्ञातं, यत् दृश्यते सर्पत्वेन वा उदकधारात्वेन वा भूच्छिद्रत्वेन वा तत् कल्पितं। यावत्पर्यन्तं रज्जुज्ञानं नास्ति तावत्पर्यन्तं तत् कल्पितं दृश्यते। तस्मात् स्व अज्ञानेन कल्पितं तत्सर्वम् अवस्तु इत्युच्यते। स्व अज्ञानकालेपि तादृश भूच्छिद्र उदकधारा सर्पत्वेन भ्रमकालेपि रज्जुस्तु स्वरूपेण अवतिष्ठते एव। तस्मात् सा रज्जुः वस्तु इत्युच्यते। एवञ्च वस्तुनि अवस्त्वारोपः अध्यारोपः इति अध्यारोपस्य लक्षणम्। अध्यासस्यापि इदमेव लक्षणम्। अतस्मिंस्तद्बुद्धिः इति ब्रह्मसूत्रभाष्ये श्रीशङ्करभगवत्पादाचार्यैः अध्यासस्य लक्षणम् उक्तमस्ति। तत्रापि एवमेव रीतिः। यथा अस्माभिः अध्यारोपस्य अयं दृष्टान्तः ज्ञातः, दाष्टान्तिकोऽपि ज्ञातव्यः। परमात्मा अत्र वस्तु। परमात्मनि त्रिकालेपि सद्रूपेण विद्यमाने वस्तुनि अवस्तुनः अज्ञान तत्कार्यस्य च प्रतीतिः अध्यारोपः इत्युच्यते। परमात्मनि अज्ञानं तत्कार्यं यत् वेदादिप्रपञ्चः भवति तत्सर्वस्यापि वस्तुनि परमात्मनि दर्शनम् आरोपः अध्यारोपः इत्युच्यते। अस्य यदा केवलं वस्तुतत्त्वज्ञानं भवति तदा अध्यारोपस्य निवृत्तिर्भवति। इयम् आरोपितस्य वस्तुनः ज्ञानात् निवृत्तिः अपवादः इत्युच्यते। यथा विद्वान् नामरूपाद् विमुक्तः इति नामरूपात्मकस्य जगतः सकाशात् विमुक्तिः विदुषः या उच्यमाना दृश्यते सा तत्र उदाहरणम् अपवादस्य। एवञ्च वस्तुनि आरोपितस्य अवस्तुनः ज्ञानेन निवृत्तिः अपवादः इति अपवादस्यापि लक्षणम्। एवञ्च अध्यारोप अपवादन्यायेन परमात्मनः उपदेशः भवति। इत्युक्तौ अज्ञानं निरूपणीयम्। अज्ञानवशात् परमात्मनि सृष्टिः निरूपणीया। वेदादिप्रपञ्चस्य सृष्टिः कथं जाता इति निरूपणीयम्। अस्य जगतः किं स्वरूपमिति अवगन्तव्यम्। अनन्तरञ्च वस्तुतस्तु आत्मैकमेव वर्तते, केवलं तद्भिन्नं जगत् वस्तुतः नास्ति, आत्मव्यतिरेकेण तस्य अभावः एव इति आत्मतत्त्वयाथात्म्य ज्ञानेन द्वैतस्य निवृत्तिः या भवति सा निवृत्तिः अपवादः इत्युच्यते। एवञ्च अध्यारोप अपवादेन तद् आत्मतत्त्वं सम्यक् वेदान्तेषु प्रपञ्चितं वर्तते। प्रकृते वयम् अज्ञानं किमिति पठामः।
अज्ञानविषये वेदान्तसारे इयं पङ्क्तिः पठिता वर्तते। अज्ञानन्तु सदसद्भ्याम् अनिर्वचनीयं त्रिगुणात्मकं ज्ञानविरोधि भावरूपं यत्किञ्चित् इति। एवञ्च ज्ञानविरोधि यत्किञ्चित् तत्त्वं तदेव अज्ञानं। तस्य किं स्वरूपमित्युक्तौ सदसद्भ्याम् अनिर्वचनीयत्वं तस्य स्वरूपम्, एवमेव भावरूपत्वं तस्य स्वरूपम्, एवमेव त्रिगुणात्मकत्वम्। एवञ्च भावरूपं त्रिगुणात्मकं सदसद्भ्याम् अनिर्वचनीयं यत् ज्ञानविरोधी तदेव अज्ञानम् इति प्रकृतवाक्यस्य अर्थः। सद् असद्भ्याम् अनिर्वचनीयम् इत्युक्तौ कः अर्थः? लोके सर्वं वस्तु अस्तित्वेन व्यवह्रियते अथवा नास्तित्वेन व्यवह्रियते। घटः अस्ति, कूपी अस्ति, पुस्तकम् अस्ति इत्यादिरूपेण अस्तित्वेन व्यवहारः भवति। अथवा उत्पीठिकायां पुस्तकं नास्ति, वायुरूपं नास्ति, तेजस्वी शीतस्पर्शः नास्ति, एवं रूपेण व्यवहारः अपि भवति। प्रपञ्चे शशे शृङ्गः केनापि न दृष्टः, तस्मात् शशशृङ्गं नास्ति इत्यादिरूपेणापि व्यवहारः भवति। एवञ्च अस्तित्वेन नास्तित्वेन च व्यवहारः भवति। किन्तु इदानीं पश्यामः, रज्जुसर्पस्य उदाहरणम् अस्माभिः दृष्टं। रज्जौ सर्पभ्रान्तिः जाता। रज्जौ यः प्रतीयमानः सर्पः सः वस्तुतः अस्ति वा न वा विचारयामः। यदि अस्ति तर्हि यथा अत्र घटः अस्ति, तस्य घटस्य कदाचिदपि अयं घटो न इति बाधो न भवति। तर्हि यदि अत्र प्रतीयमानः सर्पः सद्रूपः सत्यः तर्हि तस्य बाधा न स्यात्। किन्तु अनन्तरकाले यदा रज्जोः स्वरूपं ज्ञायते तदानीं बाधः भवति, अयं न सर्पः, इयं तु रज्जुरेव इति भवति बाधः। तद्वदेव यदि तत्र सर्पः असदिति पश्यामः, नास्ति इति जानीमः, यथा वायोरूपं नास्ति, तर्हि कदापि तस्य सत्त्वेन अस्तित्वेन प्रतीतिरेव न स्यात्। वायोरूपं कदापि अस्तित्वेन न प्रतीयते। इदं तु अज्ञानकल्पितं वस्तु सर्परूपम् अस्तित्वेन प्रतीयते। भयम् अनुभवति तद्दृष्ट्वा, सर्पः अस्ति इति भीतः पलायते। तर्हि यः प्रतीयमानः सः बाध्यते च प्रतीयते च। प्रतीयमानत्वात् असन्नास्ति, बाध्यमानत्वात् सन्नास्ति। सत्त्वेन वक्तुं न शक्यते, असत्त्वेन वक्तुं न शक्यते। तर्हि सत् असद्भ्यां निर्वक्तुम् अशक्यम्, अनिर्वचनीयम्। तद्वदेव तस्य यत् कारणम् अज्ञानं तदपि अनिर्वचनीयं, सद् असद्भ्याम् अनिर्वाच्यम्। अज्ञानस्य प्रतीतिरस्ति कार्यरूपेण, अज्ञानस्य बाधोऽपि भवति ज्ञानेन। तस्मात् अत्रापि अज्ञानस्य प्रतीयमानत्वात् बाध्यमानत्वाच्च सद् असद्भ्यां निर्वक्तुम् अशक्यत्वं, तस्मात् निर्वाच्यत्वं। ज्ञानात् निवर्तते, तस्मात् ज्ञानविरोधित्वं। त्रिगुणात्मकम् अज्ञानम्। अस्मिन् अज्ञाने सत्त्वं रजः तमः इति गुणत्रयं भवति। तदुक्तं श्रुतौ अजामेकां लोहितशुक्लकृष्णां बह्वीः प्रजाः सजमानां स्वरूपाः। तर्हि श्रुत्या एव अस्य अज्ञानस्य त्रैगुण्यं व्यवस्थापितं। सत्त्वरजस्तमो गुणात्मकं त्रिगुणम् इदम् अज्ञानम्। अपि च इदम् अज्ञानं भावरूपमिति स्वीक्रियते। किं नाम भावत्वम्? अत्र यत् भावरूपमिति पदं दृश्यते तत् अज्ञानस्य भावरूपत्वमात्रं व्यवस्थापयितुं न प्रयुक्तम्, अपि तु अभावस्यापि उपलक्षणमिदं भवति। इत्युक्तौ भावाभावविलक्षणम् इति द्योतयितुं।
अज्ञानमिदं ज्ञानस्य अभावमात्रम् इति नैयायिकाः स्वीकुर्वन्ति। अतः तन्निराकरणाय केवलम् अभावरूपं नास्ति, इदं भावरूपं चापि वर्तते इत्युक्तौ न भावं न अभावं भावाभावविलक्षणमिदं भवति इति द्योतयितुम् अयं शब्दः अत्र प्रयुक्तः विशेषणत्वेन भावरूपम् इति। वस्तुतस्तु एतादृशं किञ्चित् यद् वर्तते तस्य वस्तुतः किं स्वरूपम् इति पृच्छते चेत् किमपि वक्तुं न शक्यते। तस्मात् यत्किञ्चित् इति तत्र प्रयोगः कृतः वेदान्तसारे, यत्किञ्चित् इति। तथा च वयम् अज्ञानस्य लक्षणं ज्ञातवन्तः। ईदृशे अज्ञाने किं प्रमाणम् इति संशयः कदाचित् भवेत्। तत्र अज्ञाने प्रमाणं भवति अहम् अज्ञः इति अनुभवः। अहम् एतद्विषयं न जानामि, अयम् अनुभवः अज्ञाने प्रमाणं भवति, अहमज्ञः। अपि च सुप्त्वा उत्थितः पुरुषः वदति सुखमहमस्वाप्सं न किञ्चिदवेदिशम् इति। न किञ्चिदवेदिशम् इति अनुभवस्य यः परामर्शः वर्तते सोऽपि अज्ञाने प्रमाणं भवति। इदमज्ञानं यद् वर्तते एतावता प्रतिपादितं तद्विविधं, समष्ट्यज्ञानं व्यष्ट्यज्ञानम् इति। तत्र समष्ट्यज्ञानं माया इत्युच्यते, शुद्धसत्त्वप्रधाना भवति। शुद्धसत्त्वं नाम किं? रजस्तमोभ्याम् अनभिभूतम् इत्यर्थः। तादृशशुद्धसत्त्वप्रधाना या माया सा समष्टिः इत्युच्यते, समष्टिज्ञानम् इत्युच्यते। इयं परमेश्वरस्य उपाधिः इत्युक्तौ अस्यां मायायाम् इत्युक्तौ समष्ट्यज्ञाने उपहितं यत् चैतन्यं सः ईश्वरः इत्युच्यते। आकाशादि प्रपञ्चं स एव ईश्वरः सृजति। एवमेव मलिनसत्त्वप्रधानं यद्वर्तते अज्ञानं तद् व्यष्ट्यज्ञानं भवति। मलिनत्वं नाम किं? रजस्तमोभ्याम् अभिभूतत्वं। तादृश अज्ञाने व्यष्ट्यज्ञाने उपहितं यत् चैतन्यं सः जीवः। एवं जीवेश्वरयोः भेदः निरूप्यते। यथा अत्र उदाहरणं भवति वनं वृक्षाः इति पृथक् पृथक् बुद्धिः, किन्तु वस्तुतः अनयोः अर्थस्तु समानः। वनम् इत्यस्य वृक्षाः इत्यस्य च समान एव अर्थः, तथापि एकत्र बहुवचनं एकत्र एकवचनं। समष्टिदृष्ट्या वृक्षाणां वनमिति अस्माभिः व्यवहारः क्रियते, वनस्यैव व्यष्टिदृष्ट्या वृक्षाः इति व्यवहारः क्रियते। तद्वदेव प्रकृतेपि समष्टिदृष्ट्या माया अज्ञानं समष्ट्यज्ञानम् ईश्वरोपाधिः इति अस्माभिः व्यवहारः क्रियते, व्यष्टिदृष्ट्या अज्ञानस्य नानात्वं स्वीक्रियते। इदं यत् नाना अज्ञानं वर्तते, अज्ञानस्य नानात्वम् इदम् अवस्थाज्ञानमित्यपि व्यपदिश्यते। इदम् अवस्थाज्ञानं जीवनिष्ठं भवति। वस्तुतस्तु अज्ञानस्य आश्रयः कः इति महान् विचारः भवति। किं शुद्धचैतन्यम् आश्रयः, ईश्वरः आश्रयः वा अथवा जीवः आश्रयः वा इति विचारास्तु भवन्त्येव। प्रकृते तु वयं वदामः जीवगतानाम् अज्ञानानां व्यष्टित्वम् इति प्रकृते विद्यमानत्वात् अयं पक्षः वाचस्पतिमिश्राणां भामतीकाराणां पक्षः इति वयम् अत्र वदामः। अस्मिन् मते अज्ञानं जीवाश्रितं ब्रह्मविषयकम् इति स्वीक्रियते। यथा पूर्वमस्माभिः उक्तं समष्टिरूप अज्ञानमुपहितं चैतन्यम् ईश्वरः प्रपञ्चस्य कारणं। स च ईश्वरः सर्वज्ञः भवति, स च सर्वज्ञः सर्वेश्वरः, यः सर्वज्ञः सर्ववित्, यस्य ज्ञानमयं तपः इत्यादि श्रुत्या अयम् ईश्वरः निरूप्यते। परमात्मनः आनन्दरूपत्वं वर्तते, अज्ञानस्य आच्छादकत्वं वर्तते। अतः अनयोः परस्परं मेलनेन अज्ञाने आनन्दः आरोप्यते, परमात्मनि आच्छादकत्वम् आरोप्यते। व्यष्टि अज्ञाने उपहितः यः जीवः सः प्राज्ञः इत्युच्यते। प्रायेण अज्ञः इति व्युत्पत्त्या अस्यामवस्थायाम् ईश्वरः प्राज्ञश्च आनन्दम् अनुभवति, अज्ञानवृत्तिभिः आनन्दम् अनुभवति। अज्ञानवृत्तयः
स्वयं जडाः, अतः आनन्दं प्रकाशयितुम् असमर्थाः भवन्ति। ताः चैतन्यज्योतिषा दीप्ताः आनन्दं प्रकाशयितुं समर्थाः भवन्ति। अनयोः वेष्टिसमष्टि अज्ञानयोः अनुपहितं यत् तत्त्वं वर्तते चैतन्यं, तत् तुरीयम् इत्युच्यते। वस्तुतस्तु चतुष्टसङ्ख्याकं भवति तुरीयं। प्रकृते ईश्वरः जीवः तुरीयम् इति वस्तुतः सम्यक् न भाति, तथापि अनुपहितं चैतन्यम् इत्यर्थः। मायासङ्ख्या तुरीयम् इत्यपि तत्र प्रतिपाद्यते। चिच्चातुर्विध्यप्रक्रियायां तत् तुरीयं भवति। चित्त्रैविध्यं, चिच्चातुर्विध्यम् इत्यादि चेतनभेदप्रकाराः तत्र तन्त्रग्रन्थेषु सम्यक् निरूपिताः सन्ति। अतः अवस्थात्रयदृष्ट्या अयं चेतनः परमात्मा तुरीयशब्देन व्यपदिश्यते, तुरीयं चैतन्यम् इति। तदुक्तं माण्ड्यूक्योपनिषदि शान्तं शिवमद्वैतम् इति। अस्य पूर्वोक्तस्य अज्ञानस्य शक्तिद्वयं वर्तते। एका आवरणशक्तिः, द्वितीया विक्षेपशक्तिः। वस्तुनः याथात्म्यम् आवृणोति इति आवरणशक्तिः, आवृते तस्मिन् अवस्तु आरोपयति इति विक्षेपशक्तिः। विक्षेपशक्त्या विविधाः भावाः तत्र विक्षिप्ताः भवन्ति। ब्रह्म सत्यं ज्ञानम् अनन्तम् इत्युच्यते, विज्ञानम् आनन्दं ब्रह्म इति उच्यते। इदम् अज्ञानं ब्रह्मणः चिद्रूपत्वम् आवृणोति, आनन्दरूपत्वं च आवृणोति, सद्रूपत्वं तु नावृणोति। अत एव सर्वेषु वस्तुषु अस्ति अस्ति सत् सत् इति सद्रूपस्य अनुवेदः अस्माभिः अनुभूयते। इदानीं कश्चन संशयः भवति। अज्ञानं च परिच्छिन्नं, परमात्मा सर्वगतः, सर्वगतं परमात्मानं परिच्छिन्नमज्ञानं कथम् आवृणोति इति। तत्र समाधानं भवति, यथा परिच्छिन्नोपि मेघः सूर्यम् आच्छादयति तद्वत् इति। तदुक्तं हस्तामलके घनच्छन्नदृष्टिः घनच्छन्नमर्कं यथा मन्यते निष्प्रभं चातिमूढः तथा बद्धवद्भाति यो मूढदृष्टेः स नित्योपलब्धिस्वरूपोऽहमात्मा इति। अज्ञानस्य आवरणशक्त्या यदा परमात्मनः आवरणं भवति, तदानीं कर्तृत्वभोक्तृत्वादीनां विक्षेपाय एका संभावना भवति विक्षेपशक्तेः। अस्यां संभावनायां विक्षेपशक्तिः आत्मनि कर्तृत्वभोक्तृत्वादीन् विक्षिपति। यथा मन्दान्धकारे यदा अज्ञानेन रज्जुः आव्रियते, तदानीं विक्षेपशक्तेः एका संभावना भवति यत् अस्यां रज्जौ सर्पः, उदकधारा, भूच्छिद्रम् इत्यादि भ्रमान् उद्भावयितुं ततश्च तत्र तादृशः भ्रमः उद्भाव्यते। प्रकृते तद्वदेव परमात्मनि कर्तृत्वभोक्तृत्वादि उद्भावनाः भवन्ति विक्षेपशक्त्या। एवमेव अज्ञानस्य आवरणशक्त्या यदा चैतन्यम् आव्रियते, तदानीं जगतः सृष्टिः विक्षेपशक्त्या भवति। वस्तुतस्तु अज्ञानं जगत्सृजति इत्यत्र इदम् अस्माभिः अवगन्तव्यम्। अज्ञानं जगत्प्रति परिणामि उपादानं, चैतन्यं तदेव जगत्प्रति विवर्तोपादानम् इति ज्ञातव्यम्। वस्तुतस्तु तादृश अज्ञानस्य अधिष्ठानं यच्चैतन्यं तदेव जगत्कर्तृ। अत एव प्रपञ्चरूपेण परिणममान मायाधिष्ठानत्वम् उपादानत्वं चैतन्ये एव संगच्छति। तस्मात् उपादानं चैतन्यमेव, परिणामोपादानं तु माया भवितुमर्हति। इदं च चैतन्यं स्वप्रधानत्वेन जगत्प्रति निमित्तं भवति, स्व उपाधि मायाप्राधान्येन उपादानञ्च अपि भवति। एवञ्च एकमेव चैतन्यम् उपादानञ्च भवति, निमित्तञ्च भवति कारणमिति कृत्वा इदं चैतन्यम् अभिन्ननिमित्तोपादानम् इति स्वीक्रियते। इदञ्च ब्रह्म जगतः कर्तृ। कर्तृत्वस्य यत् लक्षणं वर्तते स्व उपादानगोचर अपरोक्षज्ञान चिकीर्षा कृतिमत्वम् इति। तत्र कार्यानुकूलज्ञानवत्वं परमात्मनि वर्तते इत्यत्र सोकामयता तदेक्षता इत्यादि श्रुतयः प्रमाणं भवति। ब्रह्मणि कार्यानुकूलज्ञानवत्वं वर्तते इति ज्ञापयितुं श्रुतयः भवन्ति सोकामयता इति।
तदेक्षत इति एवञ्च अन्याः श्रुतयः अपि भवन्ति। अस्मिन् लक्षणे कार्यानुकूलज्ञानवत्वम् अपेक्षितं, चिकीर्षा अपेक्षिता, कृतिमत्वञ्च अपेक्षितम्। एतत्त्रयमपि ब्रह्मणि सङ्गच्छते इति निरूपयितुं श्रुतयः तत्र प्रमाणं भवन्ति। तत्र सोकामयत इति श्रुतिः परमात्मनः कार्यानुकूलज्ञानवत्वं द्योतयति। सोकामयत इति श्रुतिः परमात्मनः चिकीर्षावत्वं द्योतयति। स्वयमात्मानमकुरुत इति श्रुतिः परमात्मनः क्रियावत्वं सूचयति। इत्युक्तौ परमात्मा कार्यानुकूलज्ञानवान्, चिकीर्षावान्, कृतिमान् च वर्तते। इदानीम् अस्य पाठस्य उपसंहारः क्रियते। अस्मिन् पाठे अस्माभिः वेदान्तसारग्रन्थम् अधिकृत्य गुरोः कथं प्राप्तिः स्यात्, कीदृशः गुरुः, तस्य उपदेशक्रमः कः, समित्पाणिः कथं गच्छेत् इत्यादिविषयाः ज्ञाताः। उपदेशप्रकारे अध्यारोपः अपवादश्च कथं भवति इति अस्माभिः ज्ञातम्। अध्यारोपस्य लक्षणं ज्ञातम्, अज्ञानम् अस्माभिः विचारितम्, अज्ञानस्य प्रमाणं, तस्य लक्षणं, तस्य शक्तिद्वयं, तस्य समष्टिव्यष्टिरूपेण भेदः इत्येते अंशाः अस्माभिः अधीताः। अपि च प्रपञ्चस्य सृष्टिः अस्माभिः अध्येतुम् आरब्धा। प्रपञ्चं सृष्टुं स परमात्मा प्रपञ्चं प्रति अभिन्ननिमित्तोपादानतया प्रवर्तते। किं नाम उपादानत्वं, किं नाम कर्तृत्वं, ब्रह्मणि उपादानत्वं कर्तृत्वमुभयं कथं सङ्गच्छते इत्यपि अस्माभिः ज्ञातम्। अग्रिमे पाठे सृष्टेः कः प्रकारः इति वयं ज्ञास्यामः। धन्यवादः।